मनसा स्तोत्रम् आस्तिकस्य मुनेः माता भगिनी वासुके स्थिता जरत्कारुमुनेः पत्नी मनसा देवी नमोऽस्तु ते। श्रीनारायण उवाच सा च कन्या भगवती कश्यपस्य च मानसी तेनैव मनसा देवी मनसा या च दीव्यति मनसा ध्यायते या च परमात्मानमीश्वरम् तेन सा मनसा देवी तेन योगेन दीव्यति। आत्मा रामा च सा देवी वैष्णवी सिद्धयोगिनी त्रियुगं च तपस्तप्त्वा कृष्णस्य परमात्मनः जरत्कारुशरीरं च दृष्ट्वा यत्क्षीणमीश्वरः गोपीपतिर्नाम चक्रे जरत्कारुरिति प्रभुः वाञ्छितं च ददौ तस्यै कृपया च कृपानिधिः पूजां च कारयामास चकार च स्वयं प्रभुः स्वर्गे च नागलोके च पृथिव्यां ब्रह्मलोकतः वृषं जगत्सु गौरी सा सुन्दरी च मनोहरा जगद्गौरीति विख्याता तेन सा पूजिता सती शिवशिष्या च सा देवी तेन शैवी प्रकीर्तिता विष्णुभक्तातीव शश्वत् वैष्णवी तेन कीर्तिता नागानां प्राणरक्षित्री यज्ञे पारीक्षितस्य च नागेश्वरीति विख्याता सा नागभगिनीति च विषं संहर्तुमीशाया तेन विषहरी स्मृता सिद्धयोगं हरात् प्राप तेन सा सिद्धयोगिनी महाज्ञानं च योगं च मृतसञ्जीवनीं परां महाज्ञानयुतां तां च प्रवदन्ति मनीषिणः आस्तिकस्य मुनीन्द्रस्य माता सापि तपस्विनी आस्तिकमाता विज्ञाता जगत्यां सुप्रतिष्ठिता प्रिया मुनेर्जरत्कारोर्मुनीन्द्रस्य महात्मनः योगिनो विश्वपूज्यस्य जरत्कारुप्रिया ततः जरत्कारुर्जगद्गौरी मनसा सिद्धयोगिनी वैष्णवी नागभगिनी शैवी नागेश्वरी तथा जरत्कारुप्रियास्तिक माता विषहरेति च महाज्ञानयुता चैव सा देवी विश्वपूजिता द्वादशैतानि नामानि पूजाकाले तु यः पठेत् तस्य नागभयं नास्ति तस्य वंशोद्भवस्य च
नागभीते च शयने नागग्रस्ते च मन्दिरे नागशोभे महादुर्गे नागवेष्टितविग्रहे इदं स्तोत्रं पठित्वा तु मुच्यते नात्र संशयः नित्यं पठेद्यस्तं दृष्ट्वा नागवर्गः पलायते दशलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणाम् स्तोत्रसिद्धिर्भवेद्यस्य सविषं भोक्तुमीश्वरः नागैश्च भूषणं कृत्वा स भवेन्नागवाहनः नागासनो नागतल्पो महासिद्धो भवेन्नरः अन्ते च विष्णुना सार्धं क्रीडत्येव दिवानिशम् श्रीब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे नारायणकृतं मनसा स्तोत्रं सम्पूर्णम्।